अजं निर्विकल्पं निराकारमेकम् अजं निर्विकल्पं निराकारमेकं निरानन्दमानन्दमद्वैतपूर्णं निरानन्दमानन्दमद्वैतपूर्णं परं निर्गुणं निर्विशेषं निरीहम् परं निर्गुणं निर्विशेषं निरीहं परब्रह्मरूपं गणेशं भजेम परब्रह्मरूपं गणेशं भजेम गुणातीतमानं चिदानन्दरूपं गुणातीतमानं चिदानन्दरूपं चिदाभासकं सर्वगं ज्ञानगम्यं चिदाभासकं सर्वगं ज्ञानगम्यं मुनिध्येयमाकाशरूपं परेशम् मुनिध्येयमाकाशरूपं परेशं परब्रह्मरूपं गणेशं भजेम परब्रह्मरूपं गणेशं भजेम जगत्कारणं कारणज्ञानरूपं जगत्कारणं कारणज्ञानरूपं सुरादिं सुखादिं गुणेशं गणेशं सुरादिं सुखादिं गुणेशं गणेशं जगद्व्यापिनं विश्ववन्द्यं सुरेशम् जगद्व्यापिनं विश्ववन्द्यं सुरेशं परब्रह्मरूपं गणेशं भजेम परब्रह्मरूपं गणेशं भजेम परब्रह्मरूपं गणेशं भजेम। अथ गणेशाथर्वशीर्षम् ॐ भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः व्यशेम देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ शान्तिः शान्तिः शान्तिः। ॐ नमस्ते गणपतये
त्वमेव प्रत्यक्षम् तत्त्वमसि त्वमेव केवलम् कर्तासि त्वमेव केवलम् धर्तासि त्वमेव केवलम् हर्तासि त्वमेव सर्वम् खल्विदम् ब्रह्मासि त्वम् साक्षादात्मासि नित्यम् ऋतम् वच्मि सत्यम् वच्मि अवत्वम् माम् अवभक्तारम् अवश्रोतारम् अवधातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो माम् पाहि पाहि समन्तात् त्वम् वाङ्मयस्त्वम् चिन्मयः त्वमानन्दमयस्त्वम् ब्रह्ममयः त्वम् सच्चिदानन्दाद्वितीयोऽसि त्वम् प्रत्यक्षम् ब्रह्मासि त्वम् ज्ञानमयो विज्ञानमयोऽसि सर्वम् जगदिदम् त्वत्तो जायते सर्वम् जगदिदम् त्वत्तस्तिष्ठति सर्वम् जगदिदम् त्वयि लयमेष्यति सर्वम् जगदिदम् त्वयि प्रत्येति त्वम् भूमिरापो नलो निलो नभः त्वम् चत्वारि वाक्पदानि त्वम् गुणत्रयातीतः त्वम् अवस्थात्रयातीतः त्वम् देहत्रयातीतः त्वम् कालत्रयातीतः त्वम् मूलाधारस्थितोऽसि नित्यम् त्वम् शक्तित्रयात्मकः त्वाम् योगिनो ध्यायन्ति नित्यम् त्वम् ब्रह्मा त्वम् विष्णुस्त्वम् रुद्रस्त्वमिन्द्रस्त्वमग्निस्त्वम् वायुस्त्वम् सूर्यस्त्वम् चन्द्रमास्त्वम् ब्रह्मभूर्भुवस्वरो गणादिम् पूर्वमुच्चार्य वर्णादींस्तदनन्तरम् अनुस्वारः परतरः अर्थेन्दुलसितम् तारेण रुद्धम् एतत्तव मनुस्वरूपम् गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नादः सन्धानम् सगंहिता सन्धि सैषा गणेश विद्या गणकऋषिः निसृद्गायत्री छन्दः गणपतिर्देवता ॐ गम् एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात् एकदन्तम् चतुर्हस्तम् पाशमङ्कुशधारिणम् रदम् च वरदम् हस्तैर्बिभ्राणम् मूषकध्वजम् रक्तम् लम्बोदरम् शूर्पकर्णकम् रक्तवाससम् रक्तगन्धानुलिप्ताङ्गम् रक्तपुष्पैः सुपूजितम् भक्तानुकम्पिनम् देवम् जगत्कारणमच्युतम् आविर्भूतम् च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवम् ध्यायति यो नित्यम् स योगी योगिनाम् वरः नमो व्रातपदये नमो गणपदये नमः प्रमथपदये नमस्तेऽस्तु लम्बोदरायैकदन्ताय विघ्ननाशिने शिवसुताय वरदमूर्तये नमः एतदथर्वशीर्षम् योधीते स ब्रह्मभूयाय कल्पते स सर्वविघ्नैर्न बाध्यते स सर्वत्र सुखमेधते स पञ्चमहापापात् प्रमुच्यते सायमधीयानो दिवदकृतम् पापन्नाशयति प्रातरधीयानो रात्रिकृतम् पापन्नाशयति सायम् प्रातः प्रयुञ्जानो पापो भवति सर्वत्राधीयानोपविघ्नो भवति धर्मार्थकाममोक्षम् च विन्दति इदमथर्वशीर्षमशिष्याय न देयम् यो यदि मोहाद्धास्यति स पापेयान् भवति सहस्रावर्तनाज्ञम् काममधीते तन्तमनेन साधयेत् अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थ्यामनश्नम् जपति स विद्यावान् भवति इत्यथर्वणवाक्यम्
ब्रह्माद्यावरणम् विद्यान्न बिभेति कदाचनेति यो दूर्वाङ्कुरैर्यजति स वैश्रवणोपमो भवति यो लाजैर्यजति स यशोवान् भवति स मेधावान् भवति यो मोदकसहस्रेण यजति स वाञ्छितफलमवाप्नोति यः साज्यसमिद्भिर्यजति स सर्वम् लभते स सर्वम् लभते अष्टौ ब्राह्मणान् सम्यग्ग्राहयित्वा सूर्यवर्चस्वी भवति सूर्यग्रहे महानद्याम् प्रतिमासन्निधौ वा जप्त्वा सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महाप्रत्यवायात् प्रमुच्यते स सर्वविद्भवति स सर्वविद्भवति य एवम् वेद ॐ शान्तिः शान्तिः शान्तिः। श्रीगौरी वक्त्रपद्मार्का श्रीविघ्नेशा गजानना उत्तिष्ठ सुरसम्पूज्या त्रैलोक्यम् पालनम् कुरु। श्रीगौरी वक्त्रपद्मार्का श्रीविघ्नेशा गजानना उत्तिष्ठ सुरसम्पूज्या त्रैलोक्यम् पालनम् कुरु। उत्तिष्ठोत्तिष्ठ हेरम्बा उत्तिष्ठ गणनायका उत्तिष्ठ करुणापूर्णा भक्तानाम् भाग्यदायका। उत्तिष्ठोत्तिष्ठ हेरम्बा उत्तिष्ठ गणनायका उत्तिष्ठ करुणापूर्णा भक्तानाम् भाग्यदायका। श्रीयाकुवाहन शिवात्मज दिव्यगात्रा श्रीभिन्नदन्तधनुजान्तक सूक्ष्मनेत्रा सर्वार्थिदुःखशमना फणिराजसूत्रा देवा गणेश्वर विभो तव सुप्रभातम्। श्रीयाकुवाहन शिवात्मज दिव्यगात्रा श्रीभिन्नदन्तधनुजान्तक सूक्ष्मनेत्रा सर्वार्थिदुःखशमना फणिराजसूत्रा देवा गणेश्वर विभो तव सुप्रभातम्। प्रातः स्मरामि तव मङ्गल दिव्यरूपम् सङ्कष्टनाशकममोघ सुखप्रदातम् सन्तोषदायकमनन्त वरप्रदातम् देवा गणेश्वर विभो तव सुप्रभातम्। प्रातर्वदामि तव पावन नाम मन्त्रम् प्रत्यूहनाशकमगण्य शुभप्रदातम् काम्यार्थदम् सकलसिद्धिकरम् महन्तम् देवा गणेश्वर विभो तव सुप्रभातम्। श्रीएकदन्त सुमुखा गजराजवक्त्रा श्रीशूर्पकर्ण कपिला गणलोकसेव्या श्रीस्कन्दपूर्वज सुरार्चित पादपद्म देवा गणेश्वर विभो तव सुप्रभातम्। श्रीएकदन्त सुमुखा गजराजवक्त्रा श्रीशूर्पकर्ण कपिला गणलोकसेव्या श्रीस्कन्दपूर्वज सुरार्चित पादपद्म देवा गणेश्वर विभो तव सुप्रभातम्। दुर्वार दुःखशमना जय धूम्रवर्णा सर्वाघदूर गुणबन्धुर शूर्पकर्णा स्वामी कुमार गुरवे दीक्षणा प्रवीणा देवा गणेश्वर विभो तव सुप्रभातम्। दूर्वाङ्कुरार्चन प्रिया भवभीति दूरा सर्वागमादिविनुता समरैकशूरा पर्वेन्दुगर्वहरणा गिरिजा कुमारा देवा गणेश्वर विभो तव सुप्रभातम्। दूर्वाङ्कुरार्चन प्रिया भवभीति दूरा सर्वागमादिविनुता समरैकशूरा पर्वेन्दुगर्वहरणा गिरिजा कुमारा देवा गणेश्वर विभो तव सुप्रभातम्। जम्बूफलेष्ट शशिबिम्ब विभूषमूर्धा रम्भेक्षु प्रीत श्रुतपाल कृपा विभूषा हेरम्ब मोदक प्रिया भुवनैकपोषा देवा गणेश्वर विभो तव सुप्रभातम्। श्रीमन्मधूरु शिव मन्दिर कुट्यवासा कुम्भासि क्षेत्र सुविराजित भक्तपोषा
कल्याणपट्टण विराजित बृहत्स्वरूपा देवा गणेश्वर विभो तव सुप्रभातम् श्रीमन्मधूरु शिव मन्दिर कुड्यवासा कुम्भासि क्षेत्र सुविराजित भक्तकोशा कल्याणपट्टण विराजित बृहत्स्वरूपा देवा गणेश्वर विभो तव सुप्रभातम् श्रीसामवेद प्रिय सामज दिव्य शीर्षा व्यासोक्त भारत कथा रचना समर्था सम्प्रार्थिता किल जनावनलम्ब कुक्षे देवा गणेश्वर विभो तव सुप्रभातम् श्रीह्रस्वग्रीव घन कुञ्जर दैत्य भङ्गा अक्षोभ्य दिव्य बल शोभित सुप्रदीपा विश्वदृशे धृतिमते चिर ब्रह्मचारी देवा गणेश्वर विभो तव सुप्रभातम् श्रीह्रस्वग्रीव घन कुञ्जर दैत्य भङ्गा अक्षोभ्य दिव्य बल शोभित सुप्रदीपा विश्वदृशे धृतिमते चिर ब्रह्मचारी देवा गणेश्वर विभो तव सुप्रभातम् हे पञ्चवक्त्र सकलामर पूजिताङ्ग्रे हे अग्रगण्य प्रथमार्चित विश्वनेता चामीकराभ शुभदेह प्रमोददाता देवा गणेश्वर विभो तव सुप्रभातम् अव्यक्तरूप सकलागम सन्नुताङ्गा जम्बूकपित्तपनस प्रिय भक्त सङ्गा गम्भीर दिव्य निनदाश्रित शोकभङ्गा देवा गणेश्वर विभो तव सुप्रभातम् अव्यक्तरूप सकलागम सन्नुताङ्गा जम्बूकपित्तपनस प्रिय भक्त सङ्गा गम्भीर दिव्य निनदाश्रित शोकभङ्गा देवा गणेश्वर विभो तव सुप्रभातम् विघ्नेश्वरेति शुभदेति दयामयेति सद्भक्तलोकवरदेति गजाननेति ध्यायन्ति देव तव भक्तजनाः सभक्त्या देवा गणेश्वर विभो तव सुप्रभातम् त्वद्दिव्यमङ्गलस्वरूप विलोकनार्थम् द्वारे वसन्ति तव भक्तगणाः विशुद्धाः लोकैकरक्ष श्रुतपक्ष विपक्ष शिक्षा देवा गणेश्वर विभो तव सुप्रभातम् त्वद्दिव्यमङ्गलस्वरूप विलोकनार्थम् द्वारे वसन्ति तव भक्तगणाः विशुद्धाः लोकैकरक्ष श्रुतपक्ष विपक्ष शिक्षा देवा गणेश्वर विभो तव सुप्रभातम् ब्रह्मासि त्वम् जगदिदम् सकलम् त्वमेव धर्तासि त्वम् गणपते प्रणवम् त्वमेव आत्मासि त्वम् त्वमसि शक्तित्रयात्मकम् च देवा गणेश्वर विभो तव सुप्रभातम् ब्रह्मासि त्वम् जगदिदम् सकलम् त्वमेव धत्तासि त्वम् गणपते प्रणवम् त्वमेव आत्मासि त्वम् त्वमसि शक्तित्रयात्मकम् च देवा गणेश्वर विभो तव सुप्रभातम् श्रीवासुदेव परिपूजित दिव्यपादा श्रीरामचन्द्र परिसेवित भव्य रूपा श्रीसाम्बमूर्ति परिप्रार्थित रोगनाशा देवा गणेश्वर विभो तव सुप्रभातम् श्रीवासुदेव परिपूजित दिव्यपादा श्रीरामचन्द्र परिसेवित भव्य रूपा श्रीसाम्बमूर्ति परिप्रार्थित रोगनाशा देवा गणेश्वर विभो तव सुप्रभातम् श्रीधर्मराय निरतार्चित मङ्गलाङ्गा साम्राज्य भाग्य वरदानत पापभङ्गा विद्या गणेश परिपोषित भक्त सङ्गा देवा गणेश्वर विभो तव सुप्रभातम् द्वैमातुरा जय मदोत्कट प्राज्ञ रूपा विघ्नान्तका विजयकारक विश्ववन्द्या वन्दे पुराण पुरुषा भव दुःखनाशा देवा गणेश्वर विभो तव सुप्रभातम् द्वैमातुरा जय मदोत्कट प्राज्ञ रूपा विघ्नान्तका विजयकारक विश्ववन्द्या वन्दे पुराण पुरुषा भव दुःखनाशा देवा गणेश्वर विभो तव सुप्रभातम्
श्रीभूमिरापगगनाग्निसमीररूपा गङ्गासुता परमपावन विष्णुप्रीता विश्वावना विमलभावविघातनाशा देवा गणेश्वर विभो तव सुप्रभातम् विघ्नेश विघ्नजय खण्डन दिव्य दीक्षा श्रीसिद्धिबुद्धि परिसेवित दिव्यमूर्ते सिन्धूर शोभित ललाट श्रुताळिपाला देवा गणेश्वर विभो तव सुप्रभातम् कौसुम्भवर्ण वसनद्वय शोभिताङ्गा विघ्नम् ममापहर वाञ्छित भाग्यदाता योगीश योगमय श्रीशुभयोगदाता देवा गणेश्वर विभो तव सुप्रभातम् इत्थम् महागणपतेरिह सुप्रभातम् ये मानवाः प्रतिदिनम् पठितुम् सभक्त्या तेषाम् लभन्ति सुखशान्ति विशेषभाग्यम् श्रीविघ्नराज कृपयात् निरतम् नृणानाम् इत्थम् महागणपतेरिह सुप्रभातम् ये मानवाः प्रतिदिनम् पठितुम् सभक्त्या तेषाम् लभन्ति सुखशान्ति विशेषभाग्यम् श्रीविघ्नराज कृपयात् निरतम् नृणानाम् नगराज सुतात्मजनागमुखा शुभदायक देव गणप्रमुखा वरमूषक वाहन भक्त सखा वरसिद्धि विनायक पालय माम् नगराज सुतात्मजनागमुखा शुभदायक देव गणप्रमुखा वरमूषक वाहन भक्त सखा वरसिद्धि विनायक पालय माम् कनकाभरणावर श्रीमुकुटा मददानव संहरणा विकटा पदसेवित सज्जन सन्निकटा वरसिद्धि विनायक पालय माम् गजवस्त्र सुता गजवक्त्रयुता अमरेन्द्रनुता घनशक्तियुता वरदा शुभदा सुखदा फलदा वरसिद्धि विनायक पालय माम् प्रथमार्चित हे प्रमथाधिपते प्रणुतार्ति जनावन दिव्यमते प्रणमामि सदा भुवनैकनुते वरसिद्धि विनायक पालय माम् प्रथमार्चित हे प्रमथाधिपते प्रणुतार्ति जनावन दिव्यमते प्रणमामि सदा भुवनैकनुते वरसिद्धि विनायक पालय माम् सरसाम्बुनिधे वरज्ञाननिधे नरकिन्नर यक्षनताब्जपदे विनिवारय विघ्नभयम् वरदे वरसिद्धि विनायक पालय माम् शरसम्भव पूर्वज विघ्नहरा वरकुम्भज सन्नुत भक्तपरा जय शम्भुकुमार गणाळिवरा वरसिद्धि विनायक पालय माम् शरसम्भव पूर्वज विघ्नहरा वरकुम्भज सन्नुत भक्तपरा जय शम्भुकुमार गणाळिवरा वरसिद्धि विनायक पालय माम् गजकर्ण नमो शुभवर्ण नमो वरवर्णि नमो गणनाथ नमो रदनैक विराजित वक्त्र नमो वरसिद्धि विनायक पालय माम् गजकर्ण नमो शुभवर्ण नमो वरवर्णि नमो गणनाथ नमो रदनैक विराजित वक्त्र नमो वरसिद्धि विनायक पालय माम् शशिभूषण नमो शुभवेश नमो श्रितपोष नमो चिरतोष नमो हतदोष नमो मृदुभाष नमो वरसिद्धि विनायक पालय माम् शशिभूषण नमो शुभवेश नमो श्रितपोष नमो चिरतोष नमो हतदोष नमो मृदुभाष नमो वरसिद्धि विनायक पालय माम्
परब्रह्मरूपा महाज्ञानदीपा परेशा गणेशा सदा लोकपोषा सुरेन्द्रादिदेवैः सदा ध्येयरूपा नमस्ते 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 गणेशा परब्रह्मरूपा महाज्ञानदीपा परेशा गणेशा सदा लोकपोषा सुरेन्द्रादिदेवैः सदा ध्येयरूपा नमस्ते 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 गणेशा गणेशा गुणेशा भणीशस्य गीता त्रयी वेदसारा भवानी कुमारा त्रिकोणान्तरस्था नतानेकमस्ता नमस्ते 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 गणेशा गणेशा गुणेशा फणीशस्य वीता त्रयी वेदसारा भवानी कुमारा त्रिकोणान्तरस्था नतानेकमस्ता नमस्ते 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 गणेशा अज्ञानिना मया दोषानशेषान् विहितान् सदा क्षमस्वत्वम् क्षमस्वत्वम् गणाधीशा गणाधिपा अज्ञानिना मया दोषानशेषान् विहितान् सदा क्षमस्वत्वम् क्षमस्वत्वम् गणाधीशा गणाधिपा गानज्ञानपरायणा गणपते गानाङ्गगानाम्बुधे गानश्लाघिने गानतत्त्वनिपुणा गानार्चिताङ्घ्रिद्वये गानध्यानपरायणा गजमुखा गानप्रिया गानगा गानश्रवणप्रिय गानप्राणिने गणपते गानात्मका पाहि माम् गानज्ञानपरायणा गणपते गानाङ्गगानाम्बुधे गानश्लाघिने गानतत्त्वनिपुणा गानार्चिताङ्घ्रिद्वये गानध्यानपरायणा गजमुखा गानप्रिया गानगा गानश्रवणप्रिय गानप्राणिने गणपते गानात्मका पाहि माम् गौरीशनन्दन गजानन गानलोला गौरप्रकाश गणनायक गौतमाच्य गोष्ठाय गोष्ठप्रिय गोष्ठमया गणेशा ओङ्गम् गणेश सततम् शरणम् प्रपद्ये गौरीशनन्दन गजानन गानलोला गौरप्रकाश गणनायक गौतमाच्य गोष्ठाय गोष्ठप्रिय गोष्ठमया गणेशा ओङ्गम् गणेश सततम् शरणम् प्रपद्ये ग्रन्थज्ञ ग्रन्थमय ग्रन्थप्रियान्तरङ्गा गङ्गाधरस्तुत गणाधिप गर्वनाशा गन्धानुलिप्त शुभदेह गणार्चिताङ्घ्रे ओङ्गम् गणेश सततम् शरणम् प्रपद्ये गन्धर्वसेवित पदा गणलोकपाला गन्धर्वगानश्रवणप्रिय गानशीला गन्धर्वत्राणनिपुणा गणदुःखनाशा ओङ्गम् गणेश सततम् शरणम् प्रपद्ये गन्धर्वसेवित पदा गणलोकपाला गन्धर्वगानश्रवणप्रिय गानशीला गन्धर्वत्राणनिपुणा गणदुःखनाशा ओङ्गम् गणेश सततम् शरणम् प्रपद्ये गीर्वाणभीतिहरणा ग्रहसङ्घपूज्या गीर्वाणसेवित पदाम्बुजगीतप्रीता गम्भीरनाभगणितागमवेद्यरूपा ओङ्गम् गणेश सततम् शरणम् प्रपद्ये गौणावतार गुणचक्रचरा गणेशा गीतार्थज्ञानमय ग्रन्थार्थस्वरूपा गम्भीरनाद गजदन्त गजासुरज्ञा ओङ्गम् गणेश सततम् शरणम् प्रपद्ये गौणावतार गुणचक्रचरा गणेशा गीतार्थज्ञानमय ग्रन्थार्थस्वरूपा गम्भीरनाद गजदन्त गजासुरज्ञा ओङ्गम् गणेश सततम् शरणम् प्रपद्ये गौरीतनूभव गणहित गणसेव्यपादा गोत्रार्तिनाश गुणभूष गजदन्त शस्त्रा गङ्गा नदी तट विहार गणैकराजा
ॐ गं गणेश सततं शरणं प्रपद्ये गौरी तनू भव गणहित गणसेव्य पादा गोत्रार्तिनाश गुणभूष गजदन्त शस्त्रा गंगा नदी तट विहार गणैक राजा ॐ गं गणेश सततं शरणं प्रपद्ये गर्विष्ट दुष्ट गणनाशक गीः प्रसन्ना गम्भीरगामि गुह पूजित गूढ गुल्फा गायन् मधुव्रतल सत्कटगण्य नामा ॐ गं गणेश सततं शरणं प्रपद्ये गर्विष्ट दुष्ट गणनाशक गीः प्रसन्ना गम्भीरगामि गुह पूजित गूढ गुल्फा गायन् मधुव्रतल सत्कटगण्य नामा ॐ गं गणेश सततं शरणं प्रपद्ये गौरीस्तनन्दय गुणबान्धव गर्वहन्त्री गीतार्थ तत्त्व निपुणा गुरुपूजिताङ्घ्रे ग्रन्थादिपूजित गदाधर पूज्यमाना ॐ गं गणेश सततं शरणं प्रपद्ये गौरीस्तनन्दय गुणबान्धव गर्वहन्त्री गीतार्थ तत्त्व निपुणा गुरुपूजिताङ्घ्रे ग्रन्थादिपूजित गदाधर पूज्यमाना ॐ गं गणेश सततं शरणं प्रपद्ये मङ्गलम् महनीयाय मङ्गलम् सुगुणात्मने मङ्गलम् भाग्यदाताय एकदन्ताय मङ्गलम् मङ्गलम् महनीयाय मङ्गलम् सुगुणात्मने मङ्गलम् भाग्यदाताय एकदन्ताय मङ्गलम् मङ्गलम् सूक्ष्मनेत्राय मङ्गलम् शुभदायिने मङ्गलम् स्थूलगात्राय वक्रतुण्डाय मङ्गलम् मङ्गलम् शम्भुपुत्राय मङ्गलम् दिव्यरूपिणे मङ्गलम् विघ्ननाशाय शूर्पकर्णाय मङ्गलम् मङ्गलम् शम्भुपुत्राय मङ्गलम् दिव्यरूपिणे मङ्गलम् विघ्ननाशाय शूर्पकर्णाय मङ्गलम् मङ्गलम् लम्बोदराय मङ्गलम् सौख्यदायिने मङ्गलम् ज्ञानदाताय धूम्रवर्णाय मङ्गलम् मङ्गलम् अग्रपूज्याय मङ्गलम् मञ्जुभाषिणे मङ्गलम् काम्यदाताय सुमुखायास्तु मङ्गलम् मङ्गलम् अग्रपूज्याय मङ्गलम् मञ्जुभाषिणे मङ्गलम् काम्यदाताय सुमुखायास्तु मङ्गलम् मङ्गलम् फालचन्द्राय मङ्गलम् कपिलाय च मङ्गलम् सिद्धिदाताय बुद्धिदाताय मङ्गलम् मङ्गलम् गणाध्यक्षाय मङ्गलम् महागणपते मङ्गलम् गजवक्त्राय गजकर्णाय मङ्गलम् मङ्गलम् विघ्नराजाय मङ्गलम् हरसूनवे मङ्गलम् प्रमथेशाय हेरम्बाय मङ्गलम् मङ्गलम् विघ्नराजाय मङ्गलम् हरसूनवे मङ्गलम् प्रमथेशाय हेरम्बाय मङ्गलम् मङ्गलम् लोकपालाय मङ्गलम् शोकनाशिने मङ्गलम् दिव्याङ्गाय मङ्गलम् शुभमङ्गलम् मङ्गलम् लोकपालाय मङ्गलम् शोकनाशिने मङ्गलम् दिव्याङ्गाय मङ्गलम् शुभमङ्गलम् उत्तिष्ठोत्तिष्ठ सिद्धीशा श्रीमन्मधुपुराधिपा प्रभातकालः सम्प्राप्तः मङ्गलानि कुरुष्व नः उत्तिष्ठोत्तिष्ठ सिद्धीशा श्रीमन्मधुपुराधिपा प्रभातकालः सम्प्राप्तः मङ्गलानि कुरुष्व नः दधिलोडन शब्दोऽयं श्रूयते हि गृहे गृहे उत्तिष्ठ करुणा सिन्धो सुप्रभातं तवाधुना अग्रे विभो मधुधुनी मधुरं नदन्ति भूयः प्रशंसति गुणांस्तव देव दिव्यान् आकर्ण्यतान् निज शिरांसि च कम्पयन्तः
शंसन्ति पूगविटपास्तव सुप्रभातम् वृद्धः प्रयाति जलधेरुदरम् शशाङ्कः बालो रविर्जनिमुपैति महीधराग्रे तेजोद्वयस्य युगपत्परिपश्य शोभाम् श्रीमन्मधुरपुरसम्भव सुप्रभातम् रातिर्गतेति मुदितावरताम्रचूडाः प्रातस्तराम् समयसूचनकार्यदक्षाः तारस्वनेन निनदन्ति नदन्ति दन्तिन् अन्तःप्रशान्तमखिलम् तव सुप्रभातम् अर्धोदितार्ककिरणारुणशृङ्गकोटिः पूर्वाचलोलसती काञ्चन शैलशोभः उत्तिष्ठ देव भजताम् कुरु मङ्गलानि श्रीमन्मधुरपुरसम्भव सुप्रभातम् गुञ्जन्ति मञ्जुमधुपामधुपानमत्ताः फुल्लेषु चूतकुसुमेषु सुखोपविष्टाः उत्तिष्ठ सर्वजगताम् कुरु मङ्गलानि श्रीमन्मधुरपुरसम्भव सुप्रभातम् प्राच्यङ्गनारुचिरकोमलवक्त्रबिम्बम् चुम्बत्यसौ दिनमणिर्मणिकण्ठसेव्या आशाः प्रसादसुभगा विगताभ्रशुभ्राः भित्तिप्रदर्शिततनो तव सुप्रभातम् एकत्र चूतपनसादिवनाभिरामम् चान्यत्र पूगकदलीवनराजिरम्यम् राराजते मधुपुरम् कृपया तवैव श्रीमन्मधुरपुरवल्लभ सुप्रभातम् विद्युन्मया नवनवेतव मन्दिरेऽस्मिन् दीपास्य जन्ति सुषमाम् विषमाक्षसूनो भास्वानुदेति पुरतस्तव शैलशृङ्गात् श्रीमन्मधुरपुरवल्लभ सुप्रभातम् प्रातस्तराम् तटपटेति पतन्ति पूगाः पूगीवने परिणताः पुरतस्तवात्रा रम्भा नमन्ति फलभारनता भवन्तम् श्रीमन्मधुरपुरवल्लभ सुप्रभातम् प्रातस्तराम् तटपटेति पतन्ति पूगाः पूगीवने परिणताः पुरतस्तवात्रा रम्भा नमन्ति फलभारनता भवन्तम् श्रीमन्मधुरपुरवल्लभ सुप्रभातम् काश्मीरिका सलिलशीकरशीतलोऽयम् मन्दानिलः स्पृशति सम्प्रति सुप्तलोकम् निद्राम् जहाति सहसा सकलोऽपि जन्तुः श्रीमन्मधुरपुरवल्लभ सुप्रभातम् वेदध्वनिप्रतिनिभैरिह तारनादैः भेकास्तुवन्ति पुरसः पुलिने निषण्णाः त्वामेव देव भजताम् वरकल्पवृक्षम् श्रीमन्मधुरपुरवल्लभ सुप्रभातम् अश्वत्थवृक्षैः ते पुरतः पुराणः मन्दानिलोच्छलितकोमलपर्णहस्तैः सम्पृच्छतीव कुशलम् तव वासरादौ श्रीमन्मधुरपुरवल्लभ सुप्रभातम् सन्ध्याम् समर्चयति सम्प्रति विप्रवृन्दः क्षेत्रम् च कर्षति हलेन सुशीवलौघः भास्वानुदेति मधुरम् निनदन्ति भृङ्गाः सर्वे स्वधर्मनिरताः कुरु सुप्रभातम् काश्मीरिका परमपावन पुण्यतीर्था सेयम् विशालपुलिने पुरसः स्रवन्ति स्तौति प्रभातसमये मधुरम् नदन्ति त्वामेव देव तव सम्प्रति सुप्रभातम् मातेव रक्षति सुधा मधुरेण सेयम् पूगीवनानि पयसा हि निदाघकाले देवत्वमक्षय जलाम् प्रतनुष्व पूताम् एताम् चिराय जगताम् कुरु सुप्रभातम् मातेव रक्षति सुधा मधुरेण सेयम् पूगीवनानि पयसा हि निदाघकाले देवत्वमक्षय जलाम् प्रतनुष्व पूताम् एताम् चिराय जगताम् कुरु सुप्रभातम् विघ्नाधिराज वरदम् द्विरदाननम् त्वाम् काश्मीरिका स्मरति सम्प्रति सुप्रभाते रायस्व भो भुवन मङ्गलकारिणीम् ताम् केदारमातरमिमाम् कुरु सुप्रभातम् उत्फुल्लचूतनव पल्लवलोलुपानाम् संश्रूयते कलकलः किल कोकिलानाम् उत्तिष्ठ मङ्गलतनो कुरु मङ्गलानि श्रीमन्मधुरपुरवल्लभ सुप्रभातम् निम्नोन्नतेषु पुलिनेषु परिस्रवन्ति त्वाम् मन्दगा मधुधुनी मधुरम् नदन्ति
स्तौति प्रभातसमये करुणाम्बुराशिम् श्रीमन्मधुरपुरवल्लभ सुप्रभातम् प्रातस्तरामतितराम् त्वयि सक्तचित्ताः भक्ता स्वदर्शनरथाः फलपुष्पहस्ताः आयान्ति पश्च करुणामृतवारिराशे श्रीमन्मधुरपुरवल्लभ सुप्रभातम् बालार्कबिम्ब सुकुमार मनोहराङ्गम् लोकत्रयस्तुतपदाम्बुरुहद्वयम् त्वाम् प्रातर्भजे मधुपुराधिपदिव्यमूर्ते श्रीमन्महागणपते कुरु सुप्रभातम् प्रातः स्मरामि चरणम् तव भक्तबन्धोः प्रातः स्मरामि वदनम् तव भाग्यसिन्धो दासे कुरुष्व करुणाम् करुणाम्बुराशे श्रीमन्मधुरपुरवल्लभ सुप्रभातम् दिव्याम्बराभरणभूषित भव्यमूर्तिम् भित्तिप्रदर्शित महाद्भुत दिव्यकीर्तिम् प्रातः स्मरामि वरदम् द्विरदाननम् त्वाम् श्रीमन्मधुरपुरवल्लभ सुप्रभातम् स्कन्देन तेन महितम् मदनेशयुक्तम् दुर्गाम्बया च सहितम् मणिकण्ठसेव्यम् विघ्नेश्वरम् मधुधुनीतटवासशीलम् वन्दे भवन्तमधुना कुरु सुप्रभातम् पापान्निवारयसि भक्तजनानशेषान् श्रेयस्तनोषि नमताममितम् च मोदम् प्रातः स्मरामि चरणम् तव दासबन्धो भित्तिप्रदर्शिततनो कुरु सुप्रभातम् दुष्टान् विमर्दय विनाशय शिष्टबन्धो शिष्टांश्च पालय सदा त्वयि सक्तचित्तान् लोकान् स्वधर्मनिरतान् सुखिनो विधेहि भित्तिप्रदर्शिततनो कुरु सुप्रभातम् वाचामगोचर गुणम् भुवनैकबन्धुम् त्वामेव देव भयभक्तिनतोत्तमाङ्गः प्रातर्भजे मधुधुनीतटकेलिलोलम् चित्रप्रदर्शिततनो कुरु सुप्रभातम् केदारमध्यगतमन्दिरवासशीलम् लम्बोदरम् भुवननाथमनाथनाथम् वन्दामहे सकलपापविनाशहेतुम् चित्रप्रदर्शिततनो कुरु सुप्रभातम् भेरीध्वनिर्दश दिशो मुखरीकरोति शङ्खध्वनिर्विशति सम्प्रति कर्णरन्ध्रम् संश्रूयते च तव सद्मनिवेदघोषः चित्रप्रदर्शिततनो तव सुप्रभातम् वेदम् पठन्ति वटवः पटवस्तवाग्रे दैवीम् च वाचमथ केचन वाचयन्ति विद्यार्थिनो विनयभावविनम्रशीर्षान् तांस्तान् कटाक्षय विभो कुरु सुप्रभातम् वेदम् पठन्ति वटवः पटवस्तवाग्रे दैवीम् च वाचमथ केचन वाचयन्ति विद्यार्थिनो विनयभावविनम्रशीर्षान् तांस्तान् कटाक्षय विभो कुरु सुप्रभातम् अम्बेति संस्कृतगिरम् हि गिरन्ति वत्साः काकेति संस्कृतगिरैव रटन्ति काकाः प्रातः पठन्ति सकला पशुपक्षिणोऽपि दैवी गिरम् गणपते कुरु सुप्रभातम् लालामुखात्स्रवति मोदकलम्पटस्य लम्बोदरस्य तव सम्प्रति सुप्रभाते आयान्ति पश्य नवमोदकपूर्णपात्राः केत्यर्चका भजमुदम् कुरु सुप्रभातम् लालामुखात्स्रवति मोदकलम्पटस्य लम्बोदरस्य तव सम्प्रति सुप्रभाते आयान्ति पश्य नवमोदकपूर्णपात्राः केत्यर्चका भजमुदम् कुरु सुप्रभातम् कैलासशैलशिखराग्रनिवासशीलः त्वाम् द्रष्टुमत्र गिरिराजसुता समेतः हित्वाम् गिरिम् स गिरिशः समुपागतोऽयम् श्रीमन्महागणपते तव सुप्रभातम् भोगीन्द्रभोगशयनीयशयो रमेशः त्वत्पादपङ्कज समर्चन सक्तचित्तः निद्राम् विहाय सहसा समुपागतोऽयम् श्रीमन्महागणपते तव सुप्रभातम् भक्तप्रियोऽसि भवशोकविनाशकोऽसि भाग्यप्रदोऽसि भुवनत्रय संस्तुतोऽसि बालस्थलोल्लसित बालसुधाकरोऽसि भाग्यम् किमन्यदपरम् तव सुप्रभातम् मोदप्रदोऽसि नवमोदकमोदितोऽसि
मोहान्धकारतपनोऽसि मनोहरोऽसि उत्तिष्ठ भोत्रिजगताम् कुरु मङ्गलानि श्रीमन्महागणपते तव सुप्रभातम् मोदप्रदोऽसि नवमोदकमोदितोऽसि मोहान्धकारतपनोऽसि मनोहरोऽसि उत्तिष्ठ भोत्रिजगताम् कुरु मङ्गलानि श्रीमन्महागणपते तव सुप्रभातम् यस्य स्मृतिः खलु निहन्त्य शुभानि सद्यः सद्यस्फुटाम्बुजलसच्चरणद्वयस्य सद्यो भजे मधुपुरेश्वरमीश्वरेड्यम् श्रीमन्महागणपते तव सुप्रभातम् यस्य स्मृतिः खलु निहन्त्य शुभानि सद्यः सद्यस्फुटाम्बुजलसच्चरणद्वयस्य सद्यो भजे मधुपुरेश्वरमीश्वरेड्यम् श्रीमन्महागणपते तव सुप्रभातम् मत्तद्विपेन्द्रवदनम् सदनम् गुणानाम् बुद्धिप्रदम् भुवनवन्द्यपदम् भवेद्यम् प्रातर्भजे मधुपुराधिपतिम् भवन्तम् श्रीमन्महागणपते तव सुप्रभातम् मत्तद्विपेन्द्रवदनम् सदनम् गुणानाम् बुद्धिप्रदम् भुवनवन्द्यपदम् भवेद्यम् प्रातर्भजे मधुपुराधिपतिम् भवन्तम् श्रीमन्महागणपते तव सुप्रभातम् दासोऽस्मि दासजनकल्पतरो कृपालो दासावनोत्सुक जगन्मय दासबन्धो दासाय दर्शय विभो तव दिव्यरूपम् दासप्रियः प्रियहितम् कुरु सुप्रभातम् दासोऽस्मि दासजनकल्पतरो कृपालो दासावनोत्सुक जगन्मय दासबन्धो दासाय दर्शय विभो तव दिव्यरूपम् दासप्रियः प्रियहितम् कुरु सुप्रभातम् लोकैकनाथ करुणाकर दीनबन्धो लोकैकवन्द्य नमताम् वरकामधेनो भास्वानुदेति सकलाश्च दिशः प्रसन्नाः श्रीमन्महागणपते कुरु सुप्रभातम् लोकैकनाथ करुणाकर दीनबन्धो लोकैकवन्द्य नमताम् वरकामधेनो भास्वानुदेति सकलाश्च दिशः प्रसन्नाः श्रीमन्महागणपते कुरु सुप्रभातम् संसार सिन्धु सुख दुःख तरङ्गमाला प्रक्षोभितस्य सकलस्य जनस्य लोके देवत्वमेव शरणम् करुणाम्बुराशे श्रीमन्महागणपते कुरु सुप्रभातम् संसार सिन्धु सुख दुःख तरङ्गमाला प्रक्षोभितस्य सकलस्य जनस्य लोके देवत्वमेव शरणम् करुणाम्बुराशे श्रीमन्महागणपते कुरु सुप्रभातम् प्रातः स्मरामि मधुमत्तमहास्यमीड्यम् लम्बोदरम् मधुमयम् मधुपुर्यधीशम् मोदप्रदम् मधुरमोदकमोदितम् त्वाम् श्रीमन्महागणपते कुरु सुप्रभातम् प्रातः स्मरामि मधुमत्तमहास्यमीड्यम् लम्बोदरम् मधुमयम् मधुपुर्यधीशम् मोदप्रदम् मधुरमोदकमोदितम् त्वाम् श्रीमन्महागणपते कुरु सुप्रभातम् संसेवितम् सुरगणैर्भयभक्तिनम्रैः सम्पूजितम् च मनुजैर्भवभीतिभीतैः काश्मीरिकातटनिकेतनवासशीलम् वन्दे भवन्तमधुना कुरु सुप्रभातम् संसेवितम् सुरगणैर्भयभक्तिनम्रैः सम्पूजितम् च मनुजैर्भवभीतिभीतैः काश्मीरिकातटनिकेतनवासशीलम् वन्दे भवन्तमधुना कुरु सुप्रभातम् मत्तोऽधुना नवरसालरसेन भृङ्गः च्यूताङ्कुरैः परबृहश्च परम् प्रमत्तः मत्तोऽहमस्मि तव नाम सुधारसेन श्रीमन्महागणपते कुरु सुप्रभातम् मत्तोऽधुना नवरसालरसेन भृङ्गः च्यूताङ्कुरैः परबृहश्च परम् प्रमत्तः मत्तोऽहमस्मि तव नाम सुधारसेन श्रीमन्महागणपते कुरु सुप्रभातम् नित्यम् नवैस्तव सुमैस्तव पादयुग्मम् सम्पूजयामि वरदो भव भो दयालो पीयूषवर्षिभिरमोघकृपाकटाक्षैः त्रायस्व मामहरः कुरु सुप्रभातम् नित्यम्
नित्यं नभैस्तव सुमैस्तव पादयुग्मम् सम्पूजयामि वरदो भव भोदयालो पीयूषवर्षिभिरमोघकृपाकटाक्षैः त्रायस्व मामहरः कुरु सुप्रभातम् राजन्वती भवतु भारत भूमिरेषा यावद्दिवाकर निशाकर मण्डले स्तः लोकाः स्वधर्मनिरताः सुखिनो भवन्तु श्रीमन्महागणपते कुरु सुप्रभातम् राजन्वती भवतु भारत भूमिरेषा यावद्दिवाकर निशाकर मण्डले स्तः लोकाः स्वधर्मनिरताः सुखिनो भवन्तु श्रीमन्महागणपते कुरु सुप्रभातम् मङ्गलम् मदनेशाय सिद्धिनाथाय मङ्गलम् मङ्गलम् सर्वलोकानाम् ममापि जय मङ्गलम् मङ्गलम् मदनेशाय सिद्धिनाथाय मङ्गलम् मङ्गलम् सर्वलोकानाम् ममापि जय मङ्गलम् मधुपुरेश मनीषमिभाननम् गणपतिम् वरमूषकवाहनम् अहरहश्चरः प्रणमाम्यहम् मुकुलहस्तयुगो नतमस्तकः नतसुरेश शिरोमणिरञ्जितम् जितसरोरुहशोभमहर्निशम् निखिललोकनुतम् प्रणमाम्यहम् मधुपुराधिपतेः पदपङ्कजम् अहो प्रसन्नस्य गणाधिपस्य सम्प्राप्य सन्दर्शनमस्मि धन्यः मदन्तरङ्गे प्रयतान्तरङ्गः तनोति यस्तोषतरङ्गमालाः हा हन्त भग्नदर्शनोऽपि गजाननोऽपि लम्बोदरोऽपि ननु मूषकवाहनोऽपि अत्यन्तसुन्दर वपुर्मम मानसाब्जे विद्योतसे वरद सिद्धिविनायकत्वम् कारुण्यसिन्धुरति भक्तजनैकबन्धुः लोकैकनाथ जगति त्वमनाथनाथः शक्नोति को गुणगणांस्तव लोकबन्धोः लोकोत्तरान् गणयितुम् गणनाथ लोके सञ्चिन्त्य भो गुणगणांस्तव तानशेषान् भूयो विचिन्त्य च चिन्तयित्वा मन्मानसम् बत न विन्दति तृप्तिलेशम् तृप्तिम् न विन्दति विचिन्त्य भूयः तदा मम स्यादभिलाषसिद्धिः तदैव जायेत मातिमोदः यदा जगत्पावनसच्चरित्रो मयि प्रसन्नो भगवान् गणेशः नानाविधैरयमहम् दुरितैः प्रतप्तः त्वामेव दीनशरणम् प्रपद्ये भो सिद्धिनाथ विधिविष्णो शिवस्तुताङ्घ्रे श्रीमन्महामधुपुराधिपपाहितम् माम् संसारसागरतरङ्गहृताम् तरङ्गैः कूपस्थभेतसदृशैः खलु मादृशैः सह वेदान्तवेद्यमहिमा हि कथम् नु वेद्यः विघ्नादिपो मधुपुरे विहिताधिवासः उदेति पूर्वम् कुसुमम् ततः फलम् घनोदयप्राक्तदनन्तरम् जलम् जगत्ययम् कारणकार्ययोः क्रमः तव प्रसादस्य पुरस्तु सम्पदः उदेति पूर्वम् कुसुमम् ततः फलम् घनोदयः प्राक्तदनन्तरम् जलम् जगत्ययम् कारणकार्ययोः क्रमः तव प्रसादस्य पुरस्तु सम्पदः प्रत्यूहराशिहरणप्रवणम् प्रणौमि त्वामेव यामि शरणम् वरवारणास्यम् मग्नस्य घोरभववारिनिधौ कृपालो हेरम्बदेव मम देहि करावलम्बम् प्रत्यूहराशिहरणप्रवणम् प्रणौमि त्वामेव यामि शरणम् वरवारणास्यम् मग्नस्य घोरभववारिनिधौ कृपालो हेरम्बदेव मम देहि करावलम्बम् सच्चिदानन्दरूप
സർവൈരപീഹ പരിരംഭിതകാര്യസിദ്ധ്യൈ വിഘ്നേശപൂജനമിദം ക്രിയതേത്ര സദ്ഭിഃ കൃത്വൈവ സർവമപി പുണ്യസുകർമ്മജാലം വിഘ്നാദ്രിഭേദന ഗുരോ തവ സുപ്രഭാതം. ഹേ ദേവദേവ ഭഗവൻ കരുണാകടാക്ഷൈഃ സംവീക്ഷ്യ മാം കുരു വിഭോ നിജകാര്യദക്ഷം. നോ ചേത് കഥം नु ഭഗവൻ ജഗതാം ശരണ്യഃ വിഘ്നാദ്രിഭേദനപടോ തവ സുപ്രഭാതം. देवप्रसीद भवतारकयोगिपूज्यः त्वामेव देव सततं शरणं व्रजामः. तस्मात् त्वमद्य भगवन् परिदेहि कीर्तिं विघ्नाद्रिभेदनपटो तव सुप्रभातम्. श्रीशंकर प्रियसुत प्रमथाधिनाथ विघ्नाद्रिभेदशतधारधुरं वहस्व. श्रीशैलजामुख सरोज विकासभानो विघ्नाद्रिभेदन गुरो तव सुप्रभातम्. ब्रह्मेश विष्णुसुरपूजितवैभवस्त्वम् भक्तार्तिभञ्जनविधौ प्रथमोऽसि देव. तस्मात् त्वमत्र विधिना परिपूजनीयः विघ्नाद्रिभेदनपटो तव सुप्रभातम्. श्रीशैलजाप्रियसुत प्रणतार्तिहारिन् शम्भोरसि प्रथमजः प्रथमोऽग्रगण्यः. स्कन्दाग्रजोऽसि सुमुखोऽसि विनायकोऽसि विघ्नाद्रिभेदन गुरो तव सुप्रभातम्.
विश्वेशवन्द्य विबुधाग्रज वीरवन्द्य विष्णुवादिदेव गणपूजित वैभवेश कस्यास्ति शक्तिरिहते बलवर्णनस्य विघ्नाद्रिभेदनपटु तव सुप्रभातम् स्वामिन् प्रसीद परिपालय सङ्कटात्मः त्वामेव देव शुभदं शरणं प्रपन्नाः तस्मात् त्वमद्य भजतां भव सर्वदायी विघ्नाद्रिभेदन गुरु तव सुप्रभातम्।